श्रीमते रामानुजाय नमः। श्रीमते निगमान्तमहादेशिकाय नमः। श्रीपञ्चायुधस्तुतिः प्रतिमहितं प्रोद्यद्वनमित्रद्योतं महायुधं हृदये सारसनाभं कलये सुदर्शनं साधुचक्रराजन्तं हरिमुखमरुदभिसंस्तव भवनिनदध्वस्तदनु तनुर्जदर्पः पञ्चजनाधारोऽभ्या भगवन्नाट्राजन्मः हादरः कोऽपि रुचिराङ्गदां भुजङ्गमपुङ्गभगिरिपतिकरग्रहलोसितां विदुतालसदनुजातां साधुश्रियमाश्रये शरणं सन्नन्दकमसितोज्ज्वलमोजः श्रीमत्स्वरूपधेयाङ्गं ध्यायामो बलिदैत्यध्वंसन दक्षिणमहाशयाकलितं समुपनतेषु प्रवणं विदूनितज्ञानि दृष्टपरकोटि वस्तु महाशार्गं चिरमस्तु मम श्रेयसे किमपि अनुदिनकृतिरचनकृति श्रीकृष्ण ब्रह्मतन्त्रपरकालः इष्टार्थदां यतिरिमां श्लिष्टां पञ्चायुधीय नुतिमतनोत् इति श्रीपञ्चायुधस्तुतिः समाप्ता।